स्वस्ति प्रजाभ्यो परिपालयन्तां न्यायेन मार्गेण मही महिषा गोब्राह्मणेभ्यो शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु। काले वर्षतु पर्जन्यः पृथिवी सस्यश्यामली स्वयं प्रवरहितो ब्राह्मणाः सन्तु निर्भयाः। ओम सर्वेषां स्वस्तिर्भवतु सर्वेषां शान्तिर्भवतु सर्वेषां मङ्गलं भवतु। ओम द्योः शान्ति अंतरिक्षं शान्ति पृथिवी शान्ति राप शान्ति औषधयो शान्ति वनस्पतयो शान्ति विश्वे देवाः शान्तिः सामां शान्तिरेधि। ओम पूर्णमद पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। हरि ओम नमो ब्रह्मण्य देवाय गो ब्राह्मण्य हिताय च जगद्धिताय कृष्णाय गोविंदाय नमो नमः। हरि ओम शांति शांति शांति। ओम श्री कृष्णार्पणमस्तु। सर्वेभ्यः शत्रुभ्यो नमः।